हरि ओम् श्रीमन् नारायणीयं 90வது दशकं विष्णु महत्वम् அல்லது श्रीकृष्ण परत्व निरूपणम् वृक भृगुमोगिन्यम्बरीषादिवृत्तेषु अयि तव हि महत्वं सर्वशर्वाधिजैत्रम् स्थितमिह परात्मन् निष्कलार्वागभिन्नम् किमपि यदवभातं तद्धिरूपं तवैव मूर्तित्रयेश्वर सदाशिव पञ्चकं यत् प्राहुः परात्मवपुरेव सदाशिवोऽस्मिन् तत्रेश्वरस्तु सविकुण्ठपदस्त्वमेव त्रित्वं पुनर्भजसि सत्यपदे त्रिभागे तत्रापि सात्विकतनुं तव विष्णुमाहुः धाता तु सत्त्वविरलो रजसैव पूर्णः सत्त्वोत्कटत्वमपि चास्ति तमो विकारचेष्टाधिकं च तव शङ्करनाम्नि मूर्तौ तं च त्रिमूर्त्यधिगतं परपूरुषं त्वां सर्वात्मनापि खलु सर्वमयत्वहेतोः संसन्त्युपासनविधौ तदपि स्वतस्तु त्वत्रूपमित्यतिदृढं बहुनः प्रमाणम् श्रीशङ्करोऽपि भगवन् सकलेषु तावत् त्वामेव मानयति यो न हि पक्षपाती त्वन्निष्ठमेव सहि नाम सहस्रकादि व्याख्यद्भवत्स्तुतिपरश्च गतिं गतोऽन्ते मूर्तित्रयादिगमुवाच च मन्त्रशास्त्रस्य आदौ कलाय सुषमं सकलेश्वरं त्वां ध्यानं च निष्कलमसौ प्रणवे खलूक्त्वा त्वामेव तत्र सकलं निजगातनान्यम् समस्तसारे च पुराणसङ्ग्रहे विसंशयं त्वन्महिमैव वर्ण्यते त्रिमूर्तियुक्सत्यपदत्रिभागतः परं पदं ते कथितं न शूलिनः यद्ब्राह्मकल्पैः भागवत द्वितीय स्कन्धोदितं वपुरणावृतमीशधात्रे तस्यैव नाम हरिशर्वमुखं जगाद श्रीमाधवः शिवपरोऽपि पुराणसारे ये स्वप्रकृत्यनुगुणा गिरिशं भजन्ते तेषां फलं हि दृढयैव तदीयभक्त्या व्यासो हि तेन कृतवान् अधिकारी हेतोः स्कान्दादिकेषु तव हानि वचोऽर्थवादैः भूतार्थकीर्तिरनुवाद विरुद्धवादौ त्रेधार्थवादगतयः खलु रोचनार्थाः स्कान्दादिकेषु बहवोऽत्र विरुद्धवादाः त्वत्तामसत्त्वपरिभूत्युपशिक्षणाद्याः यत्किञ्चिदप्यविदुषापि विभो मयोक्तं तन्मन्त्रशास्त्रवचनात् अभिदृष्टमेव व्यासोक्तिसारमय भागवदोपगीत क्लेशान् विधूय कुरु भक्तिभरं परात्मन् श्रीगुरुवायूरप्पा चरणौ शरणं गोपिका जीवनस्मरणं गोविन्द गोविन्द श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः।